गुरुभ्यस्तद्गुरुभ्यश्च नमो वाकमधीमहे वृणीमहे च तत्राद्यौ दंपती जगतां पति। न्यायभाष्यम् अधिकृत्य किंचिदिव विवरणं कर्तुम् इच्छामि। आदौ न्यायदर्शनम् अधिकृत्य किंचिदुच्यते। चतुर्धा विभक्ताः वेदाः ऋग्वेदः यजुर्वेदः सामवेदः अथर्ववेदश्च इति। ते च वेदाः अनादयः भवन्ति। वेदेषु उक्तानाम् अर्थानाम् उपबृंहणार्थम् इतिहासपुराणानि प्रवृत्तानि एवम् अङ्गानि उपाङ्गान्यपि भवन्ति वेदानाम्। यथा चत्वारः वेदाः अनादयः तथा अङ्गोपाङ्गान्यपि अनादीनि। वेदानां स्वरूपतः एव अनादित्वम् अङ्गानाम् उपाङ्गानाञ्च प्रवाहतः अनादित्वम् इति भारतीयानां वैदिकानां सिद्धान्तः। विद्यास्थानानि बहूनि परिगणितानि। वेदेष्वेव सर्वेषामपि विद्यास्थानानाम् उल्लेखः वर्तते। यथा मुण्डकोपनिषदि तत्रापरा ऋग्वेदो यजुर्वेदः सामवेदोऽथर्ववेदः शिक्षाकल्पो व्याकरणं निरुक्तं छन्दो ज्योतिषम् इति श्रूयते। एवमेव सुबालोपनिषदि तस्यैतस्य महतो भूतस्य निश्वसितमेव एतत् ऋग्वेदो यजुर्वेदः सामवेदः शिक्षाकल्पो व्याकरणं निरुक्तं छन्दो विचितं ज्योतिषामयनं न्यायो मीमांसा धर्मशास्त्राणि व्याख्यानान्युपव्याख्यानानि इति श्रूयते। तेषु विद्यास्थानेषु न्यायशास्त्रम् अपि परिगणितमस्ति। विद्यास्थानं नाम विद्यायाः उपायः। विद्या नाम पुरुषार्थ साधनीभूतं ज्ञानं। तस्य उपायः एव विद्यास्थान शब्देन उच्यते। विद्यास्थानानि 18 प्रसिद्धानि। अङ्गानि वेदाश्चत्वारः मीमांसा न्यायविस्तरः पुराणं धर्मशास्त्रञ्च विद्याह्येताश्चतुर्दश। आयुर्वेदो धनुर्वेदः गान्धर्वश्चेति ते त्रयः। अर्थशास्त्रञ्च विज्ञेयं विद्या 18 तु इत्येवम् 18 विद्यास्थानानि परिगणितानि। विद्यास्थानम् इति शब्दस्य पुरुषार्थ साधन ज्ञानोपायः इत्यर्थः न्यायमञ्जर्यां स्पष्टमुक्तः। वेदनं विद्या तच्च न घटादिवेदनम् अपितु पुरुषार्थ साधन वेदनं। विद्यायाः स्थानम् आश्रयः उपायः इत्यर्थः इति न्यायमञ्जरी ग्रन्थः। अतः स्पष्टं ज्ञायते पुरुषार्थ साधनीभूतं यत् ज्ञानं तस्य आश्रयः उपायः विद्यास्थान शब्दार्थः इति। 18 परिगणितेषु विद्यास्थानेषु न्यायविस्तर शब्देन न्यायदर्शनं परिगणितम्। इदञ्च न्यायदर्शनम् उपाङ्गेषु अन्तर्भवति। शिक्षा व्याकरणं छन्दो निरुक्तं ज्योतिषं तथा कल्पश्चेति षडङ्गानि वेदस्याहुर्मनीषिणः इति 6 अङ्गानि परिगणितानि। एवमेव ब्राह्मणेन निष्कारणः षडङ्गः वेदः अध्येयः ज्ञेयश्च इति शिक्षादिषु 6 अङ्गशब्दस्य प्रयोगः उपलभ्यते। उपाङ्गम् इति शब्दः कुत्र प्रयुज्यते इति चेत् यद्यपि पुराणन्यायमीमांसा धर्मशास्त्रेषु उपाङ्गशब्दः प्राक्तनग्रन्थेषु न प्रयुज्यते तथापि अङ्गानां षट्त्वं कीर्तितम् इत्यतः एतेषाम् अङ्गत्वं व्यावर्तितम्। अङ्गीभूतेभ्यः वेदेभ्यः पृथक् निर्देशश्च अस्ति। अतः अङ्गित्वमपि एतेषां व्यावर्तितम्। अतः अर्थात् न्यायादीनाम् उपाङ्गत्वं सिद्ध्यति। अतः उपाङ्गपदेन पुराणादीनि विद्यास्थानानि कैश्चित् व्यवह्रियन्ते। अतएव न्यायसूत्रवृत्तौ विश्वनाथपञ्चाननैः एकं पुराणवचनम् उदाहृतम्।
मीमांसा न्यायतर्काश्च उपाङ्गः परिकीर्तितः इति तद्वचनम्। अतः न्यायविस्तरः उपाङ्गं भवति। न्यायमञ्जरीकारीरपि एवम् अभिहितं न्यायविस्तरस्तु मूलस्तम्भभूतः सर्वविद्यानां वेदप्रामाण्यहेतुत्वात्। वेदेषु हि तार्किकरचित कुतर्कविप्लावित प्रामाण्येषु शिथिलितास्थाः कथमिव बहुवित्तव्ययायासादिसाध्यं वेदार्थानुष्ठानम् आद्रियेरन् साधवः। किं वा तदानीं स्वामिनि परिम्लाने तदनुयायिना मीमांसादि विद्यास्थानपरिजनेन कृत्यम् इति शङ्कां कृत्वा उक्तं तैः तस्मात् अशेष दुष्ट तार्किकोपमर्द द्वारक दृढतर वेद प्रामाण्य प्रत्ययाधायी न्यायोपदेश क्षमम् अक्षपादोपदिष्टम् इदं न्याय विस्तराख्यं शास्त्रं प्रतिष्ठान निबन्धनम् इति परं विद्यास्थानम् इति। एवं रीत्या न्याय विस्तरस्य विद्यास्थानत्वं समर्थितं न्यायमञ्जरीकारैः। न्यायभाष्येऽपि न्यायदर्शनस्य महिमा कीर्तयिष्यते। एतत् शास्त्र प्रतिपादित षोडश पदार्थान् उपजीव्य सर्वाः अपि विद्याः प्रवृत्ताः। इदञ्च न्यायशास्त्रं भगवता गौतमेन प्रणीतं। न्यायदर्शने 5 अध्यायाः सन्ति। प्रत्यध्यायम् आन्धिकद्वयं भवति। इदं न्यायदर्शनम् आन्वीक्षिकी, न्यायविस्तरः, न्यायशास्त्रं, न्यायविद्या, तर्कशास्त्रं, हेतुशास्त्रं, प्रमाणशास्त्रम् एवं बहुभिः नामभिः व्यपदिश्यते। आर्षं धर्मोपदेशञ्च वेदशास्त्राविरोधिना यस्तर्केण अनुसन्धत्ते स धर्मं वेदनेतरः इति मनुस्मृतिवचनम्। तत्र यस्तर्केण अनुसन्धत्ते इत्यत्र तर्कपदेन अनुमानात्मिका अन्वीक्षा विवक्षिता। अस्य न्यायसूत्रस्य भाष्यं भगवता पक्षिलस्वामिना वात्स्यायनापर नामधेयेन विरचितम्। प्रथमं सूत्रं तावत् प्रमाण प्रमेय संशय प्रयोजन दृष्टान्त सिद्धान्तावयव तर्क निर्णय वाद जल्प वितण्डा हेत्वाभास छल जाति निग्रह स्थानानां तत्त्वज्ञानात् निःश्रेयसाधिगमः इति। विवेचकानां कुत्रचित् प्रवृत्तिः प्रयोजन इच्छया एव भवति। प्रयोजनम् अनुद्दिश्य न मन्दोऽपि प्रवर्तते इति हि लोकोक्तिः। अतः प्रयोजनम् अनभिसन्धाय प्रेक्षावतां पुरुषाणां प्रवृत्तिः न भवति। अतः अस्य न्यायदर्शनस्य अध्ययने प्रवृत्त्यर्थम् आदौ प्रयोजनम् अभिधातव्यं भवति। अत एव उच्यते सिद्धार्थं सिद्धसम्बन्धं श्रोतुं श्रोता प्रवर्तते शास्त्रादौ तेन वक्तव्यः सम्बन्धः सप्रयोजनः इति। अनुबन्धचतुष्टयं वक्तव्यमस्ति। सिद्धार्थम् इत्यस्य अर्थः एवं भवति। सिद्धः अर्थः यस्य तत् सिद्धार्थं तत् शास्त्रं श्रोतुं श्रोता प्रवर्तते। सिद्धः ज्ञातः अर्थः प्रयोजनं यस्य तत् सिद्धार्थम्। एवं सिद्धसम्बन्धम् इत्यत्रापि सिद्धः ज्ञातः सम्बन्धः यस्य तत् सिद्धसम्बन्धम् इति अर्थः वर्णनीयः। अतः आदौ प्रयोजनसम्बन्धयोः प्रतिपादनार्थं भगवान् अक्षपादः प्रथमं सूत्रयति। प्रमाणादीनां षोडश पदार्थानां तत्त्वज्ञानात् निःश्रेयसाधिगमः इति। निःश्रेयसं नाम अपवर्गः मोक्षः। अत्र सम्बन्धः बहुविधः अभिहितः। तत्त्वज्ञानस्य निःश्रेयसस्य च कार्यकारणभावः सम्बन्धः। तत्त्वज्ञानं हेतुः, निःश्रेयसं
हेतुमत् अतः तयोः हेतुहेतुमद्भावः सम्बन्धः। एवं न्यायशास्त्रस्य तत्त्वज्ञानस्यापि हेतुहेतुमद्भावः सम्बन्धः। न्यायशास्त्रं तत्त्वज्ञानं प्रति कारणं, तत्त्वज्ञानं कार्यम् इति। एवं प्रमाणादीनां तत्त्वज्ञानस्य च विषयविषयीभावः सम्बन्धः। तत्त्वज्ञाने प्रमाणादयः षोडशपदार्थाः विषयीभूताः, तत्त्वज्ञानञ्च विषयी। अतः प्रमाणादेः तत्त्वज्ञानस्य च विषयविषयीभावः सम्बन्धः। एवं प्रमाणादीनां न्यायशास्त्रस्य च प्रतिपाद्यप्रतिपादकभावः सम्बन्धः। प्रमाणादिकं न्यायशास्त्रस्य प्रतिपाद्यम्, न्यायशास्त्रं प्रमाणादेः प्रतिपादकम्, तस्मात् तयोः प्रतिपाद्यप्रतिपादकभावः सम्बन्धः। एवं न्यायशास्त्रस्य निःश्रेयसस्य च प्रयोज्यप्रयोजकभावः सम्बन्धः। शास्त्रं निःश्रेयसं प्रति प्रयोजकं, निःश्रेयसं तावत् शास्त्रप्रयोज्यं भवति। अतः शास्त्रस्य निःश्रेयसस्य च प्रयोज्यप्रयोजकभावः सम्बन्धः। एवं सम्बन्धज्ञानं भवति। प्रयोजनं तु स्पष्टमेव अभिहितं। तत्त्वज्ञानात् निःश्रेयसाधिगमः इति। तत्त्वज्ञानद्वारा निःश्रेयसप्राप्तिः अस्य शास्त्रस्य प्रयोजनं। यः निःश्रेयसं प्राप्तुमिच्छति सः अत्र अधिकारी भवति। शिष्टाः प्रादिप्सितस्य ग्रन्थस्य निर्विघ्नपरिसमाप्त्यर्थम् आदौ मङ्गलमाचरन्ति। सूत्रकारेण भगवता तु अत्र मङ्गलं कुतो नाचरितम् इति चेत् तत्र समाधानद्वयं भवितुमर्हति। एकं तु समाधानं नूनं सूत्रकारेण मङ्गलं कृतं, कृतस्यापि मङ्गलस्य ग्रन्थे निबन्धनं केवलं न कृतम् इति एकं समाधानं। मुख्यं समाधानं तु प्रमाणप्रमेयेत्यादि सूत्रे प्रथमे प्रमाणपदम् आदौ श्रूयते। प्रमाणं प्राणनिलयः इति विष्णोः नामसहस्रे प्रमाणशब्दः कीर्तितः। तेन प्रमाणशब्दस्य विष्णुनामत्वम् अवगम्यते। अतः आदौ प्रमाणशब्दम् उच्चारयता भगवता गौतमेन मङ्गलं कृतमेव इति अवगन्तव्यम् इति। प्रमाणप्रमेयेत्यादि सूत्रे सर्वपदार्थप्रधानः द्वन्द्वः समासः। प्रमाणप्रमेय संशय प्रयोजन दृष्टान्त सिद्धान्तावयव तर्क निर्णय वाद जल्प वितण्डा हेत्वाभास छल जाति निग्रहस्थानानाम् इति अयं द्वन्द्वसमासः। यद्यपि पदार्थभेदे सति द्वन्द्वः भवति, अत्र च बहूनां पदार्थानाम् अभेदः वर्तते। अतः कथं द्वन्द्वः? यथा प्रमाणमपि प्रमेयमेव, अतः प्रमाणप्रमेय पदार्थयोः भेदाभावात् कथं द्वन्द्वः इति शङ्का। तत्र समाधानम् एवम् अवगन्तव्यम्। पदार्थभेदात् द्वन्द्वस्य साधुत्वम् इति न स्वीक्रियते, किन्तु पदार्थतावच्छेदकभेदादेव द्वन्द्वः इति स्वीक्रियते। प्रकृते पदार्थतावच्छेदकयोः भेदः वर्तते। प्रमाणपदम् एकं, प्रमेयपदम् अपरम्। यद्यपि प्रमाणपदार्थ प्रमेयपदार्थयोः अभेदः भवति, तथापि तत्तत्पदार्थतावच्छेदकयोः अभेदो नास्ति। प्रमाणपदार्थतावच्छेदकं प्रमाकरणत्वं। प्रमाकरणं हि प्रमाणपदार्थः, तर्हि प्रमाणपदार्थतावच्छेदकं प्रमाणत्वं प्रमाकरणत्वं। प्रमेयपदार्थः प्रमाविषयः, प्रमेयपदार्थतावच्छेदकं तु प्रमाविषयत्वं। प्रमाविषयत्वं च प्रमाकरणत्वापेक्षया भिन्नमेव। अतः द्वयोः पदार्थतावच्छेदकयोः भेदात् द्वन्द्वः अत्र साधुः इति समाधानम्। विग्रहवाक्यं कथम् अत्र वर्णनीयं चेत्
निर्देशे यथा वचनं तथा विग्रहः इति यथाश्रुत भाष्यानुसारेण एवं विग्रहं वर्णयन्ति केचन। प्रमाणानि च प्रमेयञ्च संशयश्च प्रयोजनञ्च दृष्टान्तश्च सिद्धान्तश्च अवयवाश्च तर्कश्च निर्णयश्च वादश्च जल्पश्च वितण्डा च हेत्वाभासाश्च छलञ्च जातयश्च निग्रहस्थानानि च प्रमाण प्रमेय संशय प्रयोजन दृष्टान्त सिद्धान्तावयव तर्क निर्णय वाद जल्प वितण्डा हेत्वाभास छल जाति निग्रहस्थानानि तेषाम् एवं विग्रहं वर्णयन्ति। यतः सूत्रेषु केचन एकवचनान्तेन शब्देन निर्दिष्टाः पदार्थाः, केचन पदार्थाः बहुवचनान्तेन शब्देन निर्दिष्टाः। अतः यथा वचनं तथा विग्रहः, निर्देशे यथा वचनं तथा विग्रहः इति एतदनुसारेण पूर्वोक्तरीत्या विग्रहं वर्णयन्ति केचन। प्राचीनास्तु वचनपदेन क्वचित् सौत्रं वचनं स्वीकर्तव्यं, क्वचित् आर्थं वचनं ग्राह्यं। नाम प्रमाणे प्रमेये च सौत्रं वचनं गृह्यते सप्रयोजनत्वात्। प्रयोजनं किम् इति चेत् तत्र अग्रे वक्ष्यते। दृष्टान्तादौ तु एकवचनं सप्रयोजनं न भवति, तथा च दृष्टान्ते द्विवचनं, यतः अन्वयव्यतिरेकिभेदेन दृष्टान्तद्वयं वर्तते। अतः दृष्टान्तपदात् द्विवचनमेव विग्रहवाक्ये प्रयोक्तव्यम्। संशये सिद्धान्ते छले च बहुवचनं प्रयोक्तव्यम्, यतः संशये छले च त्रैविध्यं वक्ष्यते, सिद्धान्ते चातुर्विध्यं वक्ष्यते। अतः तत्तदनुसारेण तत्तद्वचनं तत्र विग्रहवाक्ये दर्शनीयम् इति प्राचीनानाम् अभिप्रायः। नवीनास्तु वदन्ति सर्वत्र प्रथमोपस्थितत्वात् एकवचनेनैव विग्रहः। अतः प्रमाणञ्च प्रमेयञ्च संशयश्च इत्येवमेव विग्रहवाक्यं वर्णनीयम्। बहुवचनेनैव प्रमाणादीनां बहुत्वज्ञानं सम्पादनीयम् इति निर्बन्धो नास्ति। तत्तद्विभागवाक्येनैव तदवगमसम्भवात्। अतः सर्वत्र एकवचनान्तशब्देनैव विग्रहः वर्णनीयः इति नवीनानाम् अभिप्रायः।